विपरीतसत्प्रतिपक्षे अव्याप्तिवारणार्थं विशिष्टान्तर अघटितत्वदले विशिष्टान्तरविषयितानिष्टप्रयोजकतायां प्रयोजकता विशिष्टान्यत्वं निवेश्यते इत्युक्तम्। परन्तु अत्र प्रयोजकता विशिष्टान्यत्वदलनिवेशे किञ्चित् बाधकमस्ति। किं बाधकमित्युक्ते ह्रदः वन्यभावव्याप्य जलव्यापकवन्यभावकालीनजलाभाववह्नि उभयवान् इत्यत्र वन्यभावव्याप्यं यतो जलव्यापकवन्यभावकालीनजलं तद्वद्ह्रदे बाधे अतिव्याप्तिः। वन्यभावव्याप्यं यतो जलव्यापकवन्यभावकालीनजलं तद्वद्ह्रदविषयितायां बाधविषयितात्मिकायां विशेष्यदलं कथमायाति इति कश्चन प्रश्नः वर्तते। अत्र वन्यभावव्याप्यत्वांशस्य विशेषितत्वात् अत्र विशेष्यदलम् आयाति। यतो हि अत्र विशेष्यदले प्रथमयद्रूपपदेन गृह्यते वन्यभावव्याप्यवद्ह्रदत्वं तदवच्छिन्ननिरूपकताकविषयिताशालिनिश्चयाव्यवहितोत्तर अनुमतित्वव्यापकः भवति पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावः नाम हरदधर्मिकवन्यवैशिष्ट्यावगाहित्वाभावः। ततश्च द्वितीययद्रूपपदेन लभ्यते वन्यभावव्याप्यव्याप्यवद्ह्रदत्वं यतः हरदः वन्यभावव्याप्यव्याप्यवान् इति निश्चयस्य परामर्शविधया जनकत्वमस्ति। एवमेव अधिगन्तुत्यादिन्यायेन हरदः वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलवान् इत्याकारकस्यापि निश्चयस्य जनकत्वमस्ति। जनकता अनतिरिक्तवृत्तिविषयिता इत्युक्ते वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयिता भवति इति विशेष्यदलमस्ति। सत्यन्तदलं तु अवश्यं भवत्येव, परन्तु अत्र अतिव्याप्तिर्वारणीया भवति विशिष्टान्तर अघटितत्वदलेन। यतो हि अत्र जलव्यापकवन्यभावकालीनजलवद्ह्रदात्मकविशिष्टान्तरं घटकं वर्तते, परन्तु विशिष्टान्तरविषयितानिष्टप्रयोजकतायाम् अधुना प्रयोजकता विशिष्टान्यत्वदलं निवेशितमस्ति। तस्मात् जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयिता निष्ठाया प्रयोजकता सा अधुना प्रयोजकता विशिष्टान्यप्रयोजकतापदेन धर्तुं न शक्यते। यतो हि अत्र वैशिष्ट्यप्रतियोगिभूतप्रयोजकतापदेन प्रकृतबाधविषयितानिष्टप्रयोजकता गृह्यते। नाम वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्ठा प्रयोजकता। तादृशप्रयोजकता विशिष्टत्वमेव अस्ति जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्टप्रयोजकतायाम्। कथं वैशिष्ट्यमित्युक्ते वैशिष्ट्यघटकसम्बन्धद्वयमुक्तं। स्वप्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वा स्वानवच्छेदकावच्छिन्नत्वा एतदुभयसम्बन्धेन इत्युक्तं। तत्र प्रथमसम्बन्धः स्वप्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वम् इत्थमायाति। तत्र हि बाधविषयिता प्रयोज्याया अधिकरणता अस्ति हृदे वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलाभाववैशिष्ट्यावगाहित्वाभाव अधिकरणता ताम् अधिकरणतां प्रति अस्याः बाधविषयितायाः यथा प्रयोजकत्वं तद्वत् तदन्तःपातिन्याः जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितायाः अपि प्रयोजकत्वमस्तीति कृत्वा जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्ठाया प्रयोजकता सा प्रयोजकता बाधविषयितानिष्टप्रयोजकता विशिष्टा भवति स्वप्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वसम्बन्धेन। नाम एतादृशबाधविषयित्वीयप्रयोजकता निरूपितप्रयोज्यतावत्याम् अधिकरणतायां सापि जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्टप्रयोजकता भवति स्वनिरूपितप्रयोज्यतावत्त्वसम्बन्धेन। अतः तस्यां प्रयोजकतायां जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्ठायाम् एतादृशबाधविषयित्वीयप्रयोजकता समानाधिकरणभेदप्रतियोगितावच्छेदकत्वं नास्तीति अनवच्छेदकत्वं तादृश अनवच्छेदकत्वरूपसम्बन्धेन बाधविषयित्वीयप्रयोजकता वैशिष्ट्यं घटते। द्वितीयसम्बन्धस्तोक्तः स्वानवच्छेदक अवच्छिन्नत्वमिति। जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितायाः जलव्यापकवन्यभावविषयिता विशिष्टजलवद्ह्रदविषयितात्वेनापि रूपेण प्रयोजकत्वमस्ति हृदधर्मिक वन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतां प्रति इति कृत्वा जलव्यापकवन्यभावकालीनजलवद्ह्रदविषयितानिष्ठायां प्रयोजकतायां प्रकृतबाधविषयितानिष्टप्रयोजकता अनवच्छेदक अवच्छिन्नत्वमपि अस्ति।
इत्थञ्च निरुक्तसम्बन्धद्वयेन बाधविषयितानिष्टप्रयोजकता विशिष्टैव जाता जलव्यापकवन्यभावकालीन जलबद्धविषयितानिष्टप्रयोजकता इति कृत्वा तदन्यत्वविरहेण तस्याः विशिष्टान्तरविषयितापदेन धर्तुमशक्यत्वात् प्रयोजकतान्तरमादाय अत्र लक्षणसमन्वयसम्भवात् अस्मिन् बाधे अतिव्याप्तिः। अतः तत्र प्रयोजकताविशिष्टान्यत्वदनं न निवेशनीयमेव। प्रयोजकताविशिष्टान्यत्वदलं निवेश्यते चेत् वन्यभाव व्याप्य जलव्यापक वन्यभावकालीन जलाभाव वन्युभयवान् इत्यत्र तादृश जलवद्धते बाधे अतिव्याप्तिः आशंकिता। इयम् अतिव्याप्तिः न संभवति। कुत इति चेत् प्रयोजकताविशिष्टान्यत्वनिवेशकल्पे अस्माभिः अन्यदपि निवेश्यते, तेनैव अस्यापि दोषस्य वारणं भवति। कथमिति चेत् प्रयोजकताविशिष्टान्यत्वे निविष्टेपि वन्यभाव व्याप्याभाव वन्युभयवान् इति स्थले वन्यभाव व्याप्यवद्ह्रदे बाधे अतिव्याप्तिः। तत्र ह्रदः वन्यभाव व्याप्याभावान् इति निश्चयः बाधनिश्चयः। तस्मिन् बाधे कथम् अतिव्याप्तिः इति चेत् स्वविषयता स्वपदेन वन्यभाव व्याप्यवद् विषयिता स्वीक्रियते। तादृश विषयतानिष्ठ प्रयोजकता विशिष्टान्य प्रयोजकता निरूपित प्रयोज्य विशिष्टांतर विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यत्वा भावः अक्षय साध्य वैशिष्ट्यावगाहित्वा भावे आगतः। पूर्वोक्त रीत्या प्रयोजकता विशिष्टान्यत्व घटक वैशिष्ट्यं संबंधद्वयेन अत्र प्रयोजकता पदेन वन्यभाव व्याप्यवद् धृत विषयतानिष्ठ प्रयोजकता स्वीक्रियते चेत् तद्व्यापकत्वं तदा अनवच्छेदक अवच्छिन्नत्वम् इत्युभयमपि विशिष्टांतर विषयतानिष्ठ प्रयोजकतायां तावत् नास्ति। तादृश विशिष्टांतर विषयता का भवति इत्युक्तौ अत्र घटकीभूता कापि विषयता नास्ति, अन्या काचित् विषयता। तन्निष्ठ प्रयोजकता निरूपित प्रयोज्यत्व शून्यत्वस्य बाध विषयता प्रयोज्यायाम् अभावाधिकरणतायां सत्वात् विशिष्टांतर अप्रयोज्यत्व दल संगमनम्। विशेष्य दलस्य कथं संगमनमिति चेत् विरोध्यनमिति पदेन वन्यभाव व्याप्यानुमितिः स्वीक्रियते चेत् विशेष्य दलस्य संगमनम्। विशेषण दलं तावत् सत्यन्तं, विशेषण दलस्य संगमनं तावत् हृदे वन्यभाव व्याप्य वैशिष्ट्यावगाहि बुद्धित्वावच्छिन्न प्रतिबद्धताम् आदाय। एवञ्च विशेषणदलमपि अस्ति, विशेष्यदलमपि अस्ति। प्रयोजकता विशिष्टान्य प्रयोजकता निरूपित प्रयोज्यत्वा भावरूप विशिष्टांतरा घटितत्वमपि अस्ति इति कृत्वा हृदः वन्यभाव व्याप्याभाव वन्युभयवान् इत्यत्र वन्यभाव व्याप्यवद्ह्रदे बाधे अतिव्याप्तिर्भवति। इमाम् अतिव्याप्तिं वारयितुं कश्चित् कल्पः आश्रियते। यद्रूपावच्छिन्न विषयताशाली निश्चय अव्यहितोत्तर अनुमिति सामान्ये विरोधि विषयता प्रयुक्तः इत्यत्र विरोधि विषयता प्रयोज्यतावच्छेदक यद्रूप विशिष्टः पक्षे साध्य वैशिष्ट्यावगाहित्वा भावः तद्रूपावच्छिन्नः यः यद्रूपावच्छिन्न विषयताशाल निश्चय अव्यहितोत्तर अनुमिति सामान्ये विरोधि विषयता प्रयोज्यतावच्छेदक तद्रूपावच्छिन्नः यः पक्षे साध्य वैशिष्ट्यावगाहित्वा भावः
तदवच्छिन्न अनुमितिष्ठजनिता निरूपितजनकता इति रीत्या निवेशकार्यः। एवञ्च विशेष्यदळे च प्रयोज्यतावच्छेदकस्य ऐक्यं सम्पादनीयम्। प्रकृते कथम अतिव्याप्तिः उक्ता वन्यभाव व्याप्य व्याप्य वद्धते इति चेत् वन्यभाव व्याप्य व्याप्यवत् तदत्वावच्छिन्न विषयताशाली निश्चयाविहितोत्तर अनुमिति सामान्ये विरोधि विषयता प्रयोज्यतावच्छेदक यद्रूप विशिष्टः पक्षे साध्य वैशिष्ट्यावगाहित्वा भावः इति सत्यन्तस्थले हृदत्वावच्छिन्ने वन्यभाव व्याप्य व्याप्याभावत्वावच्छिन्न वैशिष्ट्यावगाहित्वा भावत्व विशिष्टः तत्र प्रयोज्यः इत्युक्तम्। विशेष्यदळे तावत् वन्यभाव व्याप्यत्वावच्छिन्न विषयक अनुमितिं विरोध्यनुमिति पदेन स्वीकृत्य दोषः कथितः। तदानीं तावत् विशेष्यदळे यद्रूपपदेन वन्यभाव व्याप्यवद्धृतत्वं स्वीकर्तव्यम्। वन्यभाव व्याप्यवद्धृतत्वावच्छिन्न विषयताशाली निश्चयाविहितोत्तर अनुमिति सामान्ये विरोधि विषयता प्रयोज्यतावच्छेदक तद्रूप विशिष्टः इति वक्तुं न शक्यते। तत्र हृदत्वावच्छिन्ने वह्नि वैशिष्ट्यावगाहित्वा भावत्वावच्छिन्नः प्रयोज्यः इति तत्र उक्तम्। सत्यन्तदळे तावत् वन्यभाव व्याप्य व्याप्याभाव वैशिष्ट्यावगाहित्वा भावः प्रयोज्यः इत्युक्तम्। एवञ्च एकत्र प्रयोज्यतावच्छेदकं वन्यभाव व्याप्य व्याप्याभाव वैशिष्ट्यावगाहित्वा भावत्वम् अपरत्र तावत् वह्निवैशिष्ट्यावगाहित्वा भावत्वम् इति कृत्वा प्रयोज्यतावच्छेदकस्य एकत्वं नास्ति इति कृत्वा तत्र अतिव्याप्तिर्वारणीया। एवञ्च प्रकृतेपि वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलवद्धृते या अतिव्याप्ति शंकिता तत्रापि सत्यन्तदळ समन्वय काले प्रयोज्यतावच्छेदकं हृदे वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलाभाव वैशिष्ट्यावगाहित्वा भावत्वं भवति। उन्नायिकदळस्य विशेषदळस्य समन्वय काले तावत् प्रयोज्यतावच्छेदकं हृदे वह्नि वैशिष्ट्यावगाहित्वा भावत्वम् इति वक्तव्यम्। यतः वन्यभाव व्याप्य व्याप्य तु अवगाहनेनैव अस्य बाधनिश्चयस्य विशेषदलाक्रान्तत्वम् अस्माभिः उच्यते। वन्यभाव व्याप्य व्याप्यं यत् जलव्यापक वन्यभावकालीन जलम् इति अवगाहने तत्र प्रतिहेतु विधया जलव्यापक वन्यभाव कालीन जलस्य अवगाहनेन वन्यभाव व्याप्य व्याप्यवत्ता निश्चयस्य तावत् परामर्श विधया जनकत्वम् अस्माभिः उच्यते। तत्र तावत् वन्य वैशिष्ट्यावगाहित्वा भाव एव प्रयोज्यतावच्छेदक रूप विशिष्टः भवति इति कृत्वा प्रयोज्यतावच्छेदक रूप भेदात् अत्र वारणं संभवति। तथा च प्रयोजकता विशिष्टान्यत्वं विशिष्टान्तर विषयतानिष्ठ प्रयोजकतायां निवेश्यते चेत् न कोऽपि दोषः। यः दोषः अत्र बाधे अतिव्याप्तिरूपः आपादितः स च विशेषणान्तरदानेन वार्यते इति। एवमपि प्रयोजकता विशिष्टान्यत्वनिवेशे किञ्चित् बाधकं भवत्येव। अधुना उच्यते बाधकं हरदः वह्निधूम उभयवान् इत्यत्र
मेयत्वविशिष्टे जलव्यापकवन्यभावसमानाधिकरण जलवद्रदे अतिव्याप्तिः इति। अत्र स्थले जलव्यापकवन्यभावसमानाधिकरण जलव्यापक धूमाभावसमानाधिकरण जलव्यापकवन्यभावसमानाधिकरण जलवद्रदः कश्चन सत्प्रतिपक्षः। तत्र घटकोऽस्ति अन्यः सत्प्रतिपक्षः जलव्यापकवन्यभावसमानाधिकरण जलवद्रदः। अधुना अतिव्याप्तिस्तु मेयत्वविशिष्टे तादृश जलव्यापकवन्यभावसमानाधिकरण जलवद्रदे। अत्र अतिव्याप्तिस्तु कथं वारणीया इत्युक्ते विशिष्टान्तराघटितत्वदलेनैव। मेयत्वविशिष्ट जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयिता प्रयोज्यायां हरदधर्मिक वन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायां विशिष्टान्तरभूत जलव्यापकवन्यभावसमानाधिकरण जलवद्रद निरूपितविषयितायाः प्रयोजकत्वमेवास्ति इत्येवम् अतिव्याप्तिर्वारणीया। परन्तु अधुना जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितानिष्ठाया प्रयोजकता तस्याः प्रयोजकता विशिष्टान्यत्वं नास्ति इति कृत्वा लक्षणघटकत्वं न सम्भवति। अत्र प्रयोजकता वैशिष्ट्य प्रतियोगिभूत प्रयोजकतापदेन गृह्यमाणा प्रयोजकता महासत्प्रतिपक्षविषयितानिष्ठ प्रयोजकता नाम जलव्यापकवन्यभावसमानाधिकरण जलव्यापक धूमाभावसमानाधिकरण जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितानिष्ठा प्रयोजकता हरदधर्मिक धूमवैशिष्ट्यावगाहित्वाभावाधिकरणता निरूपिता प्रयोजकतायं गृह्यते। तादृशप्रयोजकता वैशिष्ट्यमस्ति जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितानिष्ठ प्रयोजकतायां प्रथमसम्बन्धेन। प्रथमसम्बन्धस्तु स्वप्रयोज्याधिकरणतानिष्ठभेदप्रतियोगिता अनवच्छेदकत्वम्। जलव्यापकवन्यभावसमानाधिकरण जलव्यापक धूमाभावसमानाधिकरण जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयिता प्रयोज्याया अधिकरणता हृदे धूमवैशिष्ट्यावगाहित्वाभावाधिकरणता तां प्रति प्रयोजकत्वमस्ति गृहीता विशिष्टान्तरविषयितायाः नाम जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितायाः तादृशमहासत्प्रतिपक्षविषयिता अन्तःपातिन्याः इति कृत्वा तादृश जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितानिष्ठप्रयोजकतायाम् एतादृश महासत्प्रतिपक्षविषयित्वीयप्रयोजकता व्यापकत्वमेव सम्भवति सुनिरूपितप्रयोज्यतावत्त्वसम्बन्धेन इति प्रथमसम्बन्धः आगतः। द्वितीयसम्बन्धोऽपि भवति। यतः जलव्यापकवन्यभावसमानाधिकरण जलवद्रदविषयितायाः जलव्यापकवन्यभावविषयिता विशिष्टजलवद्रदविषयितात्वेन रूपेण प्रयोजकत्वमस्ति हृदधर्मिकवन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतां प्रति नाम पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावाधिकरणतां प्रति। तच्च रूपं प्रकृतमहासत्प्रतिपक्षविषयित्वीयप्रयोजकतावच्छेदकं रूपं न भवति इति कृत्वा महासत्प्रतिपक्षविषयित्वीयाया प्रयोजकता तदनवच्छेदकं यत् रूपं केवल जलव्यापकवन्यभावविषयिता विशिष्टजलवद्रदविषयितात्वं तदवच्छिन्नत्वमेवास्ति तादृशजलव्यापकवन्यभावविषयितानिष्ठप्रयोजकतायामिति कृत्वा तादृशजलव्यापकवन्यभावविषयितानिष्ठप्रयोजकतायां निरुक्तमहासत्प्रतिपक्षविषयित्वीयप्रयोजकतायाः वैशिष्ट्यस्य निरुक्त उभयसम्बन्धेनापि सत्त्वा सा विशिष्टान्तरविषयितानिष्ठप्रयोजकतापदेन धर्तुं नैव शक्यते इति कृत्वा प्रयोजकतान्तरमादाय अत्र लक्षणगमनसम्भवात् अतिव्याप्तिः तदवस्थैव। अतः प्रयोजकताविशिष्टान्यत्वदलं नैव निवेशनीयम्। प्रयोजकताविशिष्टान्यत्वदले निविष्टे महासत्प्रतिपक्षघटके अवान्तरसत्प्रतिपक्षे मेयत्वविशिष्टे अतिव्याप्तिः आपादिता। प्रयोजकताविशिष्टान्यत्वं किञ्चित् परिष्क्रियते। स्वविषयतात्वव्यापकरूपावच्छिन्न प्रयोजकताविशिष्टान्यत्वमिति। प्रकृते प्रथमप्रयोजकतापदेन महासत्प्रतिपक्षविषयतानिष्ठप्रयोजकता स्वीकृता। स्वव्यापकत्व स्वानवच्छेदकावच्छिन्नत्व उभयसम्बन्धेन तादृश महासत्प्रतिपक्षविषयतानिष्ठप्रयोजकता विशिष्टत्वम् अवान्तरसत्प्रतिपक्षविषयतानिष्ठप्रयोजकतायाम् आगतमिति कृत्वा विशिष्टान्तरविषयतानिष्ठप्रयोजकतापदेन
अवान्तर सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकता स्वीकर्तुं न शक्यते इति कृत्वा अन्यां प्रयोजकतां स्वीकृत्य अतिव्याप्तिः आपादिता। अत्र प्रथम प्रयोजकतायां स्वविषयतात्व व्यापकरूपावच्छिन्नत्वं यदि निवेशयामः तदानीम् इयम् आपत्तिः न भवति। स्वविषयता पदेन मेयत्व विशिष्ट अवान्तर सत्प्रतिपक्ष विषयता स्वीक्रियते। तादृश विषयतात्व व्यापकरूपं महासत्प्रतिपक्ष विषयतात्वं न भवति। महासत्प्रतिपक्ष विषयता निष्ठाया प्रयोजकता इदानीं स्वीकर्तुं न शक्यते प्रथम प्रयोजकता पदेन इति यावत्। कथमिति चेत् मेयत्व विशिष्ट अवान्तर सत्प्रतिपक्ष विषयता नाम मेयत्व विशिष्ट जलव्यापक वन्यभाव समानाधिकरण जलवद्धृतत्वावच्छिन्न विषयता। तादृश विषयितात्व व्यापकत्वं महासत्प्रतिपक्ष विषयतात्वे न भवति। तादृश विषयतात्वं केवलं मेयः जलव्यापक वन्यभाव समानाधिकरण जलवान् हृदः इति निश्चयीय विषयतायामपि तादृश विषयितात्वम् अस्ति। तत्र महासत्प्रतिपक्ष विषयतात्वं नास्ति इति कृत्वा तादृश व्यापकधर्मः महासत्प्रतिपक्ष विषयतात्वं नास्ति इति कृत्वा सधर्मः स्वीकर्तुं न शक्यते। अन्यः धर्मः स्वीक्रियते चेत् मेयत्व विशिष्ट सत्प्रतिपक्ष विषयतात्वमेव स्वीकर्तव्यं। तदवच्छिन्न प्रयोजकता व्यापकत्वं यद्यपि अवान्तर सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकतायां भवति परन्तु तद् अनवच्छेदकावच्छिन्नत्वं नास्ति इति कृत्वा द्वितीय संबन्धेन प्रयोजकता विशिष्टान्यत्वम् अवान्तर सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकतायाम् अस्ति इति कृत्वा तन्निरूपित प्रयोज्यता शून्यत्वम् अभावे नास्ति इति नातिव्याप्तिः। एवमपि ह्रदो वह्निमान् इत्यत्र मेयत्व विशिष्ट सत्प्रतिपक्षे क्वचित् अतिव्याप्तिः। ह्रदो वह्निमान् इत्यत्र वह्निव्यापकीभूताभाव प्रतियोगि जलवद्रदोऽपि सत्प्रतिपक्षः। एवं विपरीतः ह्रदवृत्ति वह्निव्यापकीभूताभाव प्रतियोगि जलमपि सत्प्रतिपक्षः। मेयत्व विशिष्ट ह्रदवृत्ति वह्निव्यापकीभूताभाव प्रतियोगि जलं तु अलक्ष्यम्। तत्र अधुना अतिव्याप्तिः। अत्र अतिव्याप्तिः कथं वारणीया भवति? विशिष्टान्तर अघटितत्वदलेनैव। मेयत्व विशिष्ट ह्रदवृत्तिवन्यव्यापकीभूताभाव प्रतियोगि जलविषयिता प्रयोज्यायां ह्रदधन्मिक वन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायां विशिष्टान्तरविषयितायाः इत्युक्ते ह्रदवृत्तिवन्यव्यापकीभूताभाव प्रतियोगि जलविषयितायाः प्रयोजकत्वमेव इति व्याप्तिर्वारणीया। परन्तु ह्रदवृत्तिवन्यव्यापकीभूताभाव प्रतियोगि जलविषयिता निष्ठाया प्रयोजकता सा अधुना धर्तुं न शक्यते। तत्र प्रयोजकता विशिष्टत्वस्यैव सत्त्वात्। यद्यपि अधुना वैशिष्ट्यप्रतियोगिभूताया प्रयोजकता तत्र एकं विशेषणं दत्तं स्वविषयितात्वव्यापकरूपावच्छिन्नत्वम् इति। इत्थञ्च स्वविषयितात्वव्यापकरूपावच्छिन्नप्रयोजकता विशिष्टान्यत्वमेव विशिष्टान्तरविषयित्वीयप्रयोजकतायां निवेशितं। तथापि ह्रदवृत्तिवन्यव्यापकीभूताभाव प्रतियोगि जलविषयितानिष्ठप्रयोजकतायाः ग्रहणं न सम्भवति। स्वपदेन मेयत्व विशिष्ट ह्रदवृत्तिवन्यव्यापकीभूताभाव प्रतियोगि जलस्य परिग्रहे तादृश जलविषयतात्वव्यापकरूपावच्छिन्नाया प्रयोजकता इत्युक्ते वन्यव्यापकीभूताभाव प्रतियोगि जलं ह्रदवृत्ति इत्याकारकज्ञानीया या ह्रदवृत्तित्वविषयिता विशिष्ट वन्यव्यापकीभूताभाव प्रतियोगि जलविषयिता तादृशविषयितात्व अवच्छिन्ना प्रयोजकता सैव स्वविषयितात्वव्यापकरूपावच्छिन्न प्रयोजकता पदेन ग्राह्या भवति। तादृश ह्रदवृत्तित्वविषयता विशिष्ट वन्यव्यापकीभूताभाव प्रतियोगि जलविषयितात्वावच्छिन्नाया प्रयोजकता तद्विशिष्टत्वमेव अस्ति ह्रदवृत्ति वन्यव्यापकीभूताभाव प्रतियोगि जलविषयितानिष्ठ प्रयोजकतायाम्।
कथमित्युक्ते तत्र प्रथमसम्बन्धो भवति स्वप्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वमिति। गृहीता प्रयोजकता हृदवृत्तित्वविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वावच्छिन्न प्रयोजकता तादृशप्रयोजकता निरूपितप्रयोज्यतावती अधिकरणता इत्युक्ते हृदधर्मिकवह्निवैशिष्ट्यावगाहित्वाभाव अधिकरणता। तन्निरूपितप्रयोज्यत्वमस्ति नाम तन्निरूपिता प्रयोज्यता इत्युक्ते भवति यथा हृदवृत्तित्वविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वावच्छिन्न प्रयोजकता तथैव अन्यविधापि प्रयोजकता। यतो हि हृदवृत्तिजलम् इत्याकारकनिश्चयविशिष्टस्य वह्निव्यापकीभूताभावप्रतियोगिजलमिति निश्चयस्य प्रतिबन्धकत्वं स्वीक्रियते। एवमेव वह्निव्यापकीभूताभावप्रतियोगिजलमिति निश्चयविशिष्टस्य हृदवृत्तिजलमिति निश्चयस्यापि प्रतिबन्धकत्वं स्वीक्रियते। एवमेव तत्र हृदवृत्तिजलविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितायाः यथा प्रयोजकत्वं तद्वत् वह्निव्यापकीभूताभावप्रतियोगिजलविषयिता विशिष्टहृदवृत्तिजलविषयितायाः अपि प्रयोजकत्वं स्वीकर्तव्यं भवति। प्रयोजकताद्वयं सिद्ध्यति परस्पर अनवच्छेदक अवच्छिन्नं प्रयोजकताद्वयं। तत्र अधुना वैशिष्ट्यप्रतियोगिभूतप्रयोजकतापदेन गृहीता अस्ति हृदवृत्तित्वविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वावच्छिन्न प्रयोजकता। तादृशप्रयोजकता निरूपितप्रयोज्यतावतीयाधिकरणता हृदधन्मिकवह्निवैशिष्ट्यावगाहित्वाभावाधिकरणता तन्निरूपिता प्रयोज्यता इत्युक्ते तन्निरूपिताया प्रयोजकता इत्युक्ते उभयविधापि प्रयोजकता भवति। नाम हृदवृत्तित्वविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वावच्छिन्न प्रयोजकता। एवमेव वह्निव्यापकीभूताभावप्रतियोगिजलविषयिता विशिष्टहृदवृत्तिजलविषयितात्वावच्छिन्ना प्रयोजकता। अतः विशिष्टान्तरविषयितापदेन या प्रयोजकता गृह्यते वह्निव्यापकीभूताभावप्रतियोगिजलविषयिता विशिष्टहृदवृत्तिजलविषयितात्वावच्छिन्न प्रयोजकता तस्यां प्रयोजकतायाम् अधुना स्वप्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वसम्बन्धेन प्रयोजकतावैशिष्ट्यमागतम्। एवं द्वितीयसम्बन्धोऽपि भवति यथा अत्र प्रयोजकताद्वयस्य स्वीकृतत्वात् प्रयोजकता अवच्छेदकरूपस्य भेदात् वैशिष्ट्यप्रतियोगिभूताया प्रयोजकता तदवच्छेदकं यद्रूपं हृदवृत्तित्वविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वावच्छिन्ना प्रयोजकता इत्युक्तत्वात् तादृश हृदवृत्तिजलविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वं तत्र प्रयोजकतावच्छेदकं रूपम् अनवच्छेदकं रूपं तु भवति वह्निव्यापकीभूताभावप्रतियोगिजलविषयितात्वविशिष्टहृदवृत्तिजलविषयितात्वम्। तञ्च तथाविध स्व अनवच्छेदक अवच्छिन्नत्वमस्ति तादृशविशिष्टान्तरविषयितानिष्टप्रयोजकतायामिति कृत्वा विशिष्टान्तरविषयितानिष्टप्रयोजकतापदेन हृदवृत्तिजलविषयिता विशिष्टवह्निव्यापकीभूताभावप्रतियोगिजलविषयितानिष्टप्रयोजकता वा अथवा वह्निव्यापकीभूताभावप्रतियोगिजलविषयिता विशिष्टहृदवृत्तिजलविषयितानिष्टप्रयोजकता वा या कापि धर्तुं नैव शक्यते। वैशिष्ट्यप्रतियोगिभूतप्रयोजकतापदेन उभयोरपि प्रयोजकतयोः ग्रहणसम्भवात् तत्तदनवच्छेदकावच्छिन्नत्वा तत्तत्प्रयोज्याधिकरणतानिष्टभेदप्रतियोगिता अनवच्छेदकत्वा एतदुभयसम्बन्धेन तादृशप्रयोजकता विशिष्टत्वस्यैव अन्यत्र प्रयोजकतायां वक्तुं शक्यत्वात्। इत्थञ्च अत्र विशिष्टान्तरविषयितानिष्टप्रयोजकतापदेन मेयत्वविशिष्टनिरुक्तसत्प्रतिपक्षविषयिता अन्तःपातिविषयिता निष्टप्रयोजकतायाः ग्रहणः सम्भवे प्रयोजकतान्तरमादाय लक्षणसमन्वयसम्भवात् मेयत्वविशिष्टे हृदवृत्तिवह्निव्यापकीभूताभावप्रतियोगिजले अतिव्याप्तिः दुरुद्धरैव। अतः प्रयोजकताविशिष्टान्यत्वं दलं नैव निवेशनीयम्। प्रयोजकताविशिष्टान्यत्वदले निवेशितेऽपि न दोषः इति उपपाद्यते। प्रयोजकताविशिष्टान्यत्वञ्च एवं निवेशितं तद्घटकीभूतं वैशिष्ट्यं स्वव्यापकत्व स्वानवच्छेदकावच्छिन्नत्व उभयसम्बन्धेन इति। तथा सति एवं दोषः आगतः हृदवृत्तिवह्निव्यापकीभूत अभावप्रतियोगी जले मेयत्वविशिष्टे अतिव्याप्तिः इति।
इमाम् अतिव्याप्तिं वारयितुं तृतीयोऽपि सम्बन्धः तत्र निवेश्यते। स्वप्रयोज्यत्वाभाव समानाधिकरण प्रयोज्यत्व निरूपितत्वम् इति कश्चित् सम्बन्धः निवेश्यते। नाम प्रयोजकता विशिष्टान्यत्व घटकीभूतं वैशिष्ट्यं स्वप्रयोज्य अधिकरणतानिष्ठ भेद प्रतियोगितानवच्छेदकत्व स्वानवच्छेदकावच्छिन्नत्व स्वनिरूपित प्रयोज्यत्वाभाव समानाधिकरण प्रयोज्यत्व निरूपितत्व एतत् तृतीय सम्बन्धेन इति। अत्र विशेषण विशेष्य भाव भेदेन हृदवृत्ति जलम् इति निश्चय विशिष्ट वह्निव्यापकीभूत अभाव प्रतियोगी जलम् इति निश्चय विषयितायाः तथैव वह्निव्यापकीभूत अभाव प्रतियोगी जल विषयता विशिष्ट हृदवृत्तित्व विशिष्ट जल विषयितायाश्च प्रयोजकता भेदः यद्यपि प्रामाणिकः प्रयोजकतावच्छेदक भेदश्च तथा एव प्रामाणिकः तथापि प्रयोज्यत्वद्वयम् अपि प्रामाणिकं तयोः प्रयोज्यत्वयोः परस्परं समानाधिकरण्यमपि अस्ति। अत्र स्वपदेन मेयत्व विशिष्ट हृदवृत्ति वह्निव्यापकीभूत अभाव प्रतियोगी जलं गृह्यते। तद्विषयितात्व व्यापक रूपं यदि हृदवृत्ति वह्निव्यापकीभूत अभाव प्रतियोगी जलत्वावच्छिन्न विषयितात्वं स्वीक्रियते तादृश विषयितात्वावच्छिन्न प्रयोजकता निरूपित प्रयोज्यत्वमेव हृदे वह्निवैशिष्ट्यावगाहित्वा भावाधिकरणतायाम् अस्ति। एकस्यामेव हृदे वह्निवैशिष्ट्यावगाहित्वा भावाधिकरणतायां प्रयोजकताद्वय निरूपित प्रयोज्यत्वद्वयमस्ति इति कृत्वा तयोः प्रयोज्यत्वयोः परस्परं समानाधिकरण्यमेव वर्तते। अतः प्रयोजकता विशिष्टत्वं परस्परं प्रयोजकताद्वयं स्वीकृत्य पूर्वं यद्यपि उपपादितं तथापि अनेन तृतीय सम्बन्धेन परस्परम् एवं प्रयोजकता वैशिष्ट्यं न भवति। हृदवृत्ति हृदवृत्तित्व विशिष्ट विषयता विशिष्ट वह्निव्यापकीभूत अभाव प्रतियोगी जलत्वावच्छिन्न विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यत्व अभाव सामानाधिकरण्यं वह्निव्यापकीभूत अभाव प्रतियोगी जल विषयता विशिष्ट हृदवृत्तित्व विशिष्ट जल विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यत्वे नास्ति, सामानाधिकरण्यमेव अस्ति। तादृश प्रयोज्यत्वाभाव सामानाधिकरण्यं नास्ति, प्रयोज्यत्व सामानाधिकरण्यमेव अस्ति इति कृत्वा तादृश प्रयोज्यत्वाभाव समानाधिकरण प्रयोज्यत्व निरूपितत्व रूपः तृतीय सम्बन्धः परस्पर प्रयोजकतायां नास्ति इति कृत्वा हृदवृत्तित्व विशिष्ट वह्निव्यापकीभूत अभाव प्रतियोगी जलत्वावच्छिन्न विषयतानिष्ठ प्रयोजकता वा वह्निव्यापकीभूत अभाव प्रतियोगी जलत्वावच्छिन्न विषयता विशिष्ट हृदवृत्ति जलत्वावच्छिन्न विषयतानिष्ठ प्रयोजकता वा द्वितीय प्रयोजकता पदेन स्वीकर्तुं शक्यते। यस्यांच प्रयोजकतायां प्रयोजकता विशिष्टान्यत्वं तृतीय सम्बन्धः भाव प्रयुक्तं भवत्येवेति नोक्त अतिव्याप्तिः भवति। एवमपि बाधघटित सत्प्रतिपक्षे अव्याप्तिवारणार्थं प्रयोजकता विशिष्टान्यत्वं निवेश्यते चेत् व्यापकता घटित सत्प्रतिपक्षमात्रे अव्याप्ति प्रसंगः। हृदो वन्यमान् इत्यत्र जलव्यापक वन्यभाव समानाधिकरण जलभद्रद विषयिता प्रयोज्यायां हृदधर्मिक वन्यवैशिष्ट्यावगाहित्वा भावाधिकरणतायां विशिष्टान्तरभूत जलव्यापक वन्यभाव कालीन जलभद्रद निरूपित विषयितानिष्ठ प्रयोजकता निरूपित प्रयोज्यत्वस्यैव सत्वात्। अत्र हि विशिष्टान्तरपदेन जलव्यापक वन्यभाव कालीन जलभद्रदः धर्तुं शक्यते।
जलव्यापकवन्यभावकालीन जलभद्रतविषयिता निष्ठाया प्रयोजकता स्वविषयितात्वव्यापकरूपावच्छिन्नप्रयोजकता विशिष्टान्या इत्युक्ते सैव जलव्यापकवन्यभावविषयिता विशिष्ट जलभद्रतविषयितात्वावच्छिन्ना प्रयोजकता ग्रहीतुं शक्यते। यतः स्वं जलव्यापकवन्यभावसमानाधिकरणजलभद्रतः तादृशजलभद्रतविषयितात्वव्यापकं रूपम् इत्युक्ते जलव्यापकवन्यभावविषयिता विशिष्टजलभद्रतविषयितात्वं तादृशविषयितात्वावच्छिन्नप्रयोजकता वैशिष्ट्यमस्ति, वैशिष्ट्यं नैव सम्भवति जलव्यापकवन्यभावकालीनजलभद्रतविषयितानिष्ठप्रयोजकतायां। यतः सा जलव्यापकवन्यभावकालीनजलभद्रतविषयितानिष्ठा प्रयोजकतापि जलव्यापकवन्यभावविषयिता विशिष्टजलभद्रतविषयितात्वावच्छिन्नैव। इत्थञ्च स्वानवच्छेदकावच्छिन्नत्वं नास्ति, स्वावच्छेदकावच्छिन्नत्वस्यैव सत्त्वात् इति कृत्वा तस्य सम्बन्धस्य विरहेण सम्बन्धत्रयेण वैशिष्ट्यं न घटते इति कृत्वा सम्बन्धत्रयेण विशिष्ट अन्यत्वं तत्र सम्भवति जलव्यापकवन्यभावकालीनजलभद्रतविषयितानिष्ठायां प्रयोजकतां। तादृशप्रयोजकतानिरूपितप्रयोज्यतावत्वमेव अस्ति हरदधर्मिकवन्यवैशिष्ट्यावगाहित्वाभाव अधिकरणतायाम् इति व्यापकताघटितसत्प्रतिपक्षमात्रे जलव्यापकवन्यभावसमानाधिकरणजलभद्रतादौ अव्याप्तिप्रसङ्गः। अतः अव्याप्तेः वारणार्थं कर्तव्यमस्ति विशिष्टान्तरे तादृशदलद्वयस्य निवेश एव। तादृशविशिष्टान्तरे दलद्वयस्य निवेशने सति जलव्यापकवन्यभावकालीनजलभद्रतः विशिष्टान्तरत्वेन ग्रहीतुं न शक्यते। यतः विरोध्यनमिति जनकतावच्छेदकत्वघटितं दलं तत्र नायाति इति कृत्वा तमादाय अव्याप्तिप्रसङ्गः व्यापकताघटितसत्प्रतिपक्षमात्रे वारयितुं शक्यते। अतः विशिष्टान्तरे तादृशदलद्वयनिवेशनमेव उचितं, न तु बाधघटितसत्प्रतिपक्षे अव्याप्तिवारणाय विशिष्टान्तरविषयितानिष्ठप्रयोजकतायां प्रयोजकता विशिष्टान्यत्वनिवेशनम्। तथा सति तादृशत्वं यदि निवेश्यते वन्यभाव व्याप्य व्यापी उभयवद् अतिव्याप्तिः इति शंका। इयं शंका एवं वार्यते, तादृशत्वम् अस्माभिः न निवेश्यते। यतः तादृशत्वं निवेश्यते चेदपि पुनः व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिः भवत्येव। तत्र तादृश विशिष्टान्तरपदेन वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलवद्धतः स्वीकर्तुं शक्यते। वन्यभाव व्याप्य व्याप्यत्व अवगाहनात् अयं तावत् तादृशः भवति। तादृशो नाम जनकतावच्छेदक विषयिताकत्व एवं प्रयोजकत्व उभयघटित रूपाक्रान्तः। तादृशः भवति वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलवद्धतः। तादृश विशिष्टान्तरं यदि स्वीक्रियते, तादृश विशिष्टान्तर विषयितामादाय पुनः व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिर्भवत्येव। अतः किं कर्तव्यम् इति चेत् तादृशत्वं न निवेशनीयं। व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिः कथं वारणीया इति चेत् उच्यते विशिष्टान्तरे उभयाभावः निवेशनीयः। प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्टान्यत्व प्रतिहेतु व्यापक साध्याभाव विषयक निश्चय घटित धर्मावच्छिन्न प्रयोजकतावत्व उभयाभाववत्वं विशिष्टान्तरे निवेशनीयम्। इदानीं पूर्वोक्तः अव्याप्तिदोषः न संभवति। व्यापकताघटितसत्प्रतिपक्षस्थले अव्याप्तिः शङ्किता। तत्र विशिष्टान्तरपदेन वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलवद्धतो वा केवल जलव्यापक वन्यभावकालीन जलवद्धतो वा स्वीकर्तुं न शक्यते। तत्र हि
प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्ट अन्यत्वमेव अस्ति। विषयता वैशिष्ट्यञ्च पूर्वोक्त संबंधेन तादात्म्य निरूपितत्व अन्यतर संबंधेन अत्र सामानाधिकरण्यस्य अघटकत्वात् अस्मिन् विशिष्टान्तरे प्रतिहेतु व्यापक साध्याभाव कालीन प्रतिहेतुमत् पक्षे प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्ट अन्यत्वमस्ति। तथैव प्रतिहेतु व्यापक साध्याभाव विषयक निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्वमपि अस्ति। जलव्यापकः वन्यभावः जलमाश्च हृदः इति निश्चय विशिष्ट निश्चयत्वेन यथा जलव्यापक वन्यभाव समानाधिकरण जलवान हृदः जलव्यापक वन्यभाव कालीन जलवान हृद इति निश्चयोः एका प्रतिबंधकता उच्यते, तथैव प्रयोजकतापि तन्निश्चयीय विषयितयोः एकैव स्वीक्रियते इति कृत्वा तादृश निश्चय घटित धर्मावच्छिन्न प्रयोजकतावत्वमपि अस्मिन् विशिष्टान्तरे वर्तते इति कृत्वा उभयाभावः नास्ति इति एतादृश विशिष्टान्तरं स्वीकर्तुं न शक्यते। ततः अव्याप्त्यापादनमपि कर्तुं न शक्यते इति। व्यापकताघटित सत्प्रतिपक्षस्य संग्रहार्थं विशिष्टान्तरविषयितायाम् उभयाभावं निवेश्य जलव्यापकवन्यभावकालीन जलवद्रतविषयिता वारिता अस्ति। परन्तु जलव्यापकवन्यभावकालीन जलवद्रतविषयिता एवं रीत्या वार्यते चेत् पूर्वोक्ता उभयवद्रता अतिव्याप्तिः तदवस्थैव भवति। जलव्यापकवन्यभावकालीन जल वन्यभावव्याप्य व्याप्य उभयवद्रते अतिव्याप्तिराशङ्किता आसीत् पूर्वं, सा अतिव्याप्तिः पुनः तदवस्था। यतो हि तादृश उभयवद्रतविषयिता प्रयोज्यायां हरतधर्मिकवन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायां विशिष्टान्तरभूत जलव्यापकवन्यभावकालीन जलवद्रत निरूपित विषयितायाः प्रयोजकत्वमेव अस्ति इति अतिव्याप्तिर्वारणीया वस्तुतः तत्र। परन्तु अधुना जलव्यापकवन्यभावकालीन जलवद्रतविषयिता निरुक्त उभयाभाववद्विशिष्टान्तरविषयिता नैव भवति। यतः तस्यां जलव्यापकवन्यभावकालीन जलवद्रतविषयितायां प्रतिहेतुव्यापकसाध्याभावसमानाधिकरण प्रतिहेतुविषयता विशिष्टान्यत्वमस्ति। तस्याः उभयवद्रतविषयितायाः सत्प्रतिपक्षविषयिता अनात्मकत्वात्। परन्तु प्रतिहेतुव्यापकता विशिष्टसाध्याभावविषयकनिश्चयवैशिष्ट्यघटितधर्मावच्छिन्न प्रयोजकतावत्वं तु अस्ति। जलव्यापको वन्यभावः जलवांस्तः हृदः इति निश्चययोः या प्रतिबन्धकता स्वीक्रियते सा प्रतिबन्धकता जलव्यापकवन्यभावसमानाधिकरण जलवान्द्रधा इति निश्चये जलव्यापकवन्यभावकालीन जलवान्द्रधा इति निश्चयेऽपि वर्तते। तञ्च सा प्रतिबन्धकता तत्हृदयसाधारणी। एवमेव जलव्यापकवन्यभावकालीन जलवद्रतविषयिता जलव्यापकवन्यभावसमानाधिकरण जलवद्रतविषयिता किञ्च जलव्यापको वन्यभावः इति निश्चयकालीन जलवान्द्रधा इत्याकारकनिश्चयीया या जलवद्रतविषयिता तत्तृतीयसाधारणी एकैव प्रयोजकता स्वीक्रियते। इत्थञ्च अत्र प्रयोजकतायाः ऐक्यात् जलव्यापकवन्यभावकालीन जलवद्रतविषयिता निष्ठाया प्रयोजकता सा अवश्यं प्रतिहेतुव्यापकसाध्याभावविषयकनिश्चयवैशिष्ट्यघटितधर्मावच्छिन्नैव भवति। ततश्च तस्यां विषयितायां निरुक्त उभयमेव अस्ति, न तु उभयाभावः इति कृत्वा उभयाभाववद्विशिष्टान्तरविषयितापदेन अस्य जलव्यापकवन्यभावसमानकालीन जलवद्रतविषयित्वस्य ग्रहण असम्भवात्। विशिष्टान्तरविषयित्वस्य परिग्रहे तदप्रयोज्यत्वस्यैव सम्भवात्। उभयवद्रतविषयिता प्रयोज्याधिकरणतायां तस्मिन् उभयवद्रते अतिव्याप्तिः दुरुद्धरैव। अतः तत्र उभयाभावविशेषणं नैव निवेशनीयम्। अत्र अतिव्याप्तिः एवं वार्यते। तत्र विशिष्टान्तरविषयितापदेन प्रतिहेतुव्यापकसाध्याभावसमानाधिकरण प्रतिहेतुमत्पक्षविषयता स्वीक्रियते। तस्यां विषयितायाम् उभयाभावः वर्तते। प्रतिहेतुव्यापकसाध्याभावसमानाधिकरण प्रतिहेतुमत्पक्षविषयितायां
प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्ट अन्यत्वं नास्ति इति कृत्वा तदभावात् उभयाभावः आगच्छति। एकसत्त्वेपि द्वयं नास्ति इति रीत्या। तथा च विशिष्टान्तर विषयिता पदेन तत्स्थले प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु मत्पक्ष विषयिता इति स्वीक्रियते। तन्निष्ठ प्रयोजकता निरूपित प्रयोज्यत्वस्यैव सत्वाद अप्रयोज्यत्वं नास्ति इति तत्र अतिव्याप्तिः वारयितुं शक्यते इति समाधानम्। वयवद्रद विषयिता प्रयोज्यायाम् अधिकरणतायां जलव्यापकवन्यभाव समानाधिकरण जलवद्रदात्मक सत्प्रतिपक्ष विषयितायाः प्रयोजकत्वमस्ति इति कृत्वा अतिव्याप्तिवारणं यत्कृतं तत्तु न युज्यते। यतो हि जलव्यापकवन्यभाव समानाधिकरण जलवान्द्रधा इत्याकारक निश्चयीय विषयितायाः प्रयोजकत्वं स्वीक्रियते। तादृश विषयिताशालि निश्चयोत्तर जायमानानमिति निष्ठ ह्रदधर्मिक वन्यवैशिष्ट्यावगाहित्वाभावाधिकरणता व्यक्तिं प्रति स्वनिष्ठ प्रतिबद्धतावच्छेदकधर्माभावस्य स्वाव्यवहित पूर्ववृत्ति प्रतिबंधकता अवच्छेदकीभूत धर्म प्रयुक्तत्वम् इति नियमः। तथा च जलव्यापक वन्यभावकालीन जल वन्यभाव व्याप्य व्याप्य एतदुभयवद्रद विषयक निश्चय अव्यवहितोत्तर जायमान अनमिति निष्ठां ह्रदधर्मिक वन्यवैशिष्ट्य अवगाहित्वाभाव अधिकरणता व्यक्तिं प्रति प्रयोजकत्वं सम्भवति केवलं तत्पूर्वतन निश्चयीय विषयितायाः इत्युक्ते उभयवद्रद विषयितायाः एव। उभयवद्रद विषयितान्तः पाति जलव्यापक वन्यभावकालीन जलवद्रद विषयितायाः सम्भवेत् न तो कालान्तरेण ज्ञानीय विषयितायाः जलव्यापक वन्यभाव समानाधिकरण जलवद्रद विषयितात्मिकायाः सत्प्रतिपक्ष विषयितायाः। तथा च विशिष्टान्तर विषयितापदेन तस्याः सत्प्रतिपक्ष विषयितायाः ग्रहण सम्भवेपि तत्प्रयुक्तत्वं तु नास्त्येव। निरुक्त उभयवद्रद विषयिता प्रयोज्य अधिकरणतायामिति अतिव्याप्तिः दुर्वारैव। पूर्वं वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जल उभयवद्रदे अतिव्याप्तिः शंकिता। सा अतिव्याप्तिः जलव्यापक वन्यभाव समानाधिकरण जलवद्रद विषयितायाः विशिष्टान्तर विषयितापदेन स्वीकारेण वारयितुं शक्यते इति शंकितम्। तत्रोक्तं पूर्वपक्षिणा स्वपूर्ववृत्ति प्रतिबंधकतावच्छेदक धर्मस्य स्वनिष्ठ प्रतिबद्धतावच्छेदक धर्माभाव प्रयोजकत्वम् इति नियमात् वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जल उभयवद्रद विषयक निश्चयीय विषयिता प्रयोज्यत्वं तादृश निश्चय अव्यवहितोत्तर वृत्ति निश्चयनिष्ठ प्रतिबद्धतावच्छेदक धर्माभाव वर्ति भवति न तु तादृश प्रतिबद्धतावच्छेदक धर्माभावं प्रति प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु मत्पक्ष विषयितायाः प्रयोजकत्वं तस्याः विषयितायाः स्वपूर्ववृत्ति ज्ञानीयत्व अभावात् इति तत्र समाधीयते। प्रतिबंधकतायाः प्रतिबंधकतावच्छेदकता भेदेन भेदः तथा प्रयोजकतायाः अपि प्रयोजकतावच्छेदकता भेदात् भेदः। प्रयोजकतावच्छेदकता भेदश्च क्वचित् प्रयोजकतावच्छेदक भेदात् क्वचिच्च प्रयोजकतावच्छेदकतावच्छेदक भेदात्। अत्र अयम् अभिप्रायः तत्र प्रयोजकतावच्छेदकम् एकमेव। कथमिति चेत् निरूप्य निरूपक भावापन्न
विषयता हि प्रयोजिका भवति। जलव्यापक वन्यभाव समानाधिकरण जलवद्धृत विषयिता, जलव्यापक वन्यभाव कालीन जलवद्धृत विषयिता च एक प्रयोजकता विशिष्टे भवतः। प्रयोजकतावच्छेदकं हि एकं, जलव्यापक वन्यभावत्वावच्छिन्न विषयता विशिष्ट जलवद्धृत विषयतात्वेन रूपेण उभयोः विषयतयोः संग्रहः भवति। अस्य धर्मस्य विषयताद्वयेऽपि सत्त्वात् तदवच्छिन्न प्रयोजकता एका उभयत्र अस्ति इति कृत्वा विशिष्टान्तर विषयिता पदेन जलव्यापक वन्यभाव समानाधिकरण जलवद्धृत विषयितायाः स्वीकारे तन्निष्ठ प्रयोजकता निरूपित प्रयोज्यता शून्यत्वस्य स्वविषयता प्रयोज्य पक्ष धर्मिक साध्य वैशिष्ट्यावगाहित्वाभावाधिकरणतायाम् अभावात् नातु व्याप्तिः वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभाव कालीन जल उभयवद्धृते इति। जलव्यापक वन्यभाव समानाधिकरण जलवद्धृत विषयितायाः जलव्यापक वन्यभाव कालीन जलवद्धृत विषयितायाश्च हृदतन्मिक वन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतां प्रति प्रयोजकतैक्यं यतः तयोः प्रयोजकता अवच्छेदकम् एकमेव इत्युक्तम्। भवतु तत्र तयोः प्रयोजकतयोः ऐक्यं तावतापि निरुक्त उभयवद्धृते अतिव्याप्तेर्वारणं तु दुःशकमेव। यतोहि अत्र अधुना विशिष्टान्तरविषयितायाम् उभयाभावः एकः निवेशनीयो भवति। अन्यथा व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिर्भवति। तथा हि जलव्यापको वन्यभावः इति निश्चयविशिष्टस्य हृदो जलवान् इति निश्चयस्य हृदे जलम् इत्याकारकनिश्चयस्य च अनुगतेन रूपेण प्रतिबन्धकत्वं ये स्वीकुर्वन्ति तेषां मते तद्विषयितयोः प्रयोजकत्वमपि एकमेव भवितुमर्हति। जलव्यापक वन्यभाव विषयिता विशिष्टा या जलत्वावच्छिन्न विषयिता निरूपित हृदत्वावच्छिन्न विषयिता तादृशविषयितात्वेन रूपेण एकैव प्रयोजकता स्वीकर्तव्या भवति तद्विषयितयोः। इत्थञ्च हृदवृत्ति जलव्यापक वन्यभाव समानाधिकरण जले अव्याप्तिर्भवति। स्वविषयितापदेन हृदवृत्ति जलव्यापक वन्यभाव समानाधिकरण जलविषयितायाः परिग्रहे तत्प्रयोज्यायां हृदधर्मिक वन्यवैशिष्ट्यावगाहित्वाभाव अधिकरणतायां विशिष्टान्तरविषयिता प्रयोज्यत्वमेव अस्ति। विशिष्टान्तरविषयितापदेन अधुना गृह्यते जलव्यापक वन्यभाव समानाधिकरण जलवद्धृत विषयिता। तादृश जलवद्धृत विषयिता निष्ठाया प्रयोजकता इत्युक्ते हृदवृत्ति जलव्यापक वन्यभाव समानाधिकरण जलविषयिता निष्ठाया प्रयोजकता सैव प्रयोजकता स्वीक्रियते। तस्याः प्रयोजकतायाः प्रयोजकता विशिष्टान्यत्वमपि सम्भवति। यतः अनयोः प्रयोजकतयोः अवच्छेदकरूपम् एकमेव इति कृत्वा स्व अनवच्छेदकावच्छिन्नत्वसम्बन्धाभावेन तद्घटितसम्बन्धत्रयेण वैशिष्ट्यं नास्ति इति सम्बन्धत्रयेण विशिष्टान्यत्वम् अवश्यं सम्भवति। इत्थञ्च विशिष्टान्तरविषयितानिष्ठप्रयोजकतापदेन जलव्यापकवन्यभावसमानाधिकरणजलवद्धृतविषयितानिष्ठप्रयोजकतायाः अनुगतरूपावच्छिन्नायाः परिग्रहे तन्निरूपितप्रयोज्यत्वमेवास्ति। हृदवृत्ति जलव्यापकवन्यभावसमानाधिकरणजलविषयिता प्रयोज्याधिकरणतायामिति व्यापकताघटितसत्प्रतिपक्षमात्रे अव्याप्तिः स्यात्। एतदव्याप्तिपरिहारार्थं विशिष्टान्तरविषयितायां कश्चन उभयाभावः निवेशनीयः। स च स्वावच्छिन्नघटकता अनवच्छेदकधर्मावच्छिन्नत्व प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुविषयता विशिष्टत्व एतदुभयाभावः। अत्र प्रतिहेतुविषयता विशिष्टत्वं पूर्वोक्तरीत्येव तादात्म्यस्वनिरूपितत्व अन्यतरसम्बन्धेन। अधुना तु जलव्यापकवन्यभावसमानाधिकरणजलवद्धृतविषयिता विशिष्टान्तरविषयितापदेन धर्तुं न शक्यते।
तत्र उभयस्यैव सत्त्वात् स्वपदेन ह्रदवृत्तिजलव्यापकवन्यभावसमानाधिकरणजलत्वस्य परिग्रहे तादृशजलत्वावच्छिन्नघटकता अनवच्छेदकधर्मः भवति जलव्यापकवन्यभावसमानाधिकरणजलवद्रथत्वम्। तथाविधघटकता अनवच्छेदकधर्म अवच्छिन्नत्वमेव अस्ति जलव्यापकवन्यभावसमानाधिकरणजलवद्रथविषयितायाम्। ततः परं प्रतिहेतुव्यापकसाध्यापनाधिकरणप्रतिहेतुविषयता विशिष्टत्वमेव वर्तते तस्यां जलव्यापकवन्यभावसमानाधिकरणजलवद्रथविषयितायाम्। तस्याः विषयितायाः सत्प्रतिपक्षविषयितात्मकत्वात् तत्र जलव्यापकवन्यभावसमानाधिकरणजलविषयितावैशिष्ट्यस्य निरूपितत्वसम्बन्धेन सत्त्वात्। इत्थञ्च निरुक्त उभयवत्वस्यैव तस्यां जलव्यापकवन्यभावसमानाधिकरणजलवद्रथविषयितायां सत्त्वात् तदुभयाभावः नास्ति इति कृत्वा तस्याः विशिष्टान्तरविषयितापदेन धर्तुमशक्यत्वात् बाधादिविशिष्टान्तरविषयिताम् आदाय लक्षणसमन्वयसम्भवात् अस्मिन् व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिर्वार्यते। इत्थञ्च एतादृश उभयाभावः अवश्यं निवेशनीयः इत्यायातम्। अत्र च प्रतियोगिकुक्षौ स्वावच्छिन्नघटकता अनवच्छेदकधर्मावच्छिन्नत्वं यदि न निवेश्यते तर्हि मेयत्वविशिष्टे व्यापकताघटितसत्प्रतिपक्षे अतिव्याप्तिः स्यात्। यतो हि मेयत्वविशिष्टव्यापकताघटितसत्प्रतिपक्षविषयितायाः स्वविषयितापदेन ग्रहणे विशिष्टान्तरविषयितापदेन व्यापकताघटितसत्प्रतिपक्षविषयिता ग्राह्या भवति। परन्तु तत्र प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुविषयता विशिष्टत्वमेव अस्ति इति तदभावविरहेण तस्याः ग्रहण असम्भवे अन्यविशिष्टान्तरविषयितामादाय लक्षणसमन्वयसम्भवात् मेयत्वविशिष्टे व्यापकताघटितसत्प्रतिपक्षे अतिव्याप्तिः स्यात्। अतः स्वावच्छिन्नघटकता अनवच्छेदकधर्मावच्छिन्नत्वं निवेशितम्। यदि तु प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुविषयता विशिष्टत्वं न निवेश्यते प्रतियोगिकुक्षौ तर्हि असम्भवेव स्यात्। सत्प्रतिपक्षविषयितायाः स्वविषयितापदेन परिग्रहे विशिष्टान्तरविषयितापदेन बाधादिदोषान्तरविषयितामादाय लक्षणसमन्वयः कार्यः। परन्तु दोषान्तरविषयितायाः स्वावच्छिन्नघटकता अनवच्छेदकधर्मावच्छिन्नत्वमेव अस्ति इति कृत्वा तादृशदोषान्तरीयविषयितायाः अपि विशिष्टान्तरविषयितापदेन ग्रहण असम्भवात् तदप्रसिद्धिनिबन्धना असम्भवैव स्यादित्यतः प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुविषयिता विशिष्टत्वं निवेशितम्। इत्थञ्च उभयाभावे निवेशिते विशिष्टान्तरविषयितायां प्रकृते ह्रदोवन्यमानित्यत्र जलव्यापकवन्यभावकालीनजलवन्यभावव्याप्य उभयवद्रते अतिव्याप्तेर्वारणं न सम्भवति। तत्र विशिष्टान्तरविषयितापदेन जलव्यापकवन्यभावसमानाधिकरणजलवद्रतविषयितायाः ग्रहण असम्भवात्। तत्र हि अधुना उभयमेव अस्ति। स्वपदेन निरुक्त उभयवद्रतत्वस्य परिग्रहे उभयवद्रतत्वावच्छिन्नघटकता अनवच्छेदकधर्मः जलव्यापकवन्यभावसमानाधिकरणजलवद्रतत्वम्। तदवच्छिन्नत्वमेव अस्ति जलव्यापकवन्यभावसमानाधिकरणजलवद्रतविषयितायाम्। एवं प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुविषयता विशिष्टत्वं च अस्ति। इत्थम् उभयस्यैव सत्त्वे उभयाभावविरहात् तादृश उभयाभाववती या विशिष्टान्तरविषयिता इत्युक्ते निरुक्तसत्प्रतिपक्षविषयिता नैव भवति इति तादृशसत्प्रतिपक्षविषयितामादाय उभयवद्रते अतिव्याप्तेर्वारणं दुःशकमेव। यया रीत्या अत्र अतिव्याप्तिः शङ्किता तयैव रीत्या वारणमपि अत्र वक्तुं शक्यते। स्वविषयतायामपि उभयाभावः निवेश्यते। स्वविषयतायां प्रतिहेतुव्यापकसाध्याभावसमानाधिकरण प्रतिहेतुविषयता विशिष्टान्यत्व प्रतिहेतुव्यापक साध्याभावनिश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्व उभयाभावः निवेश्यते। अत्र स्वविषयता वन्यभाव व्याप्य
जलव्यापक वन्यभावकालीन जलवद्धृत विषयिता जल उभयवद्धृत विषयिता तस्यां विषयितायाम् अयम् उभयाभावः नास्ति अतः नातिव्याप्तिः। कथमिति चेत् वन्यभावव्याप्य व्याप्य जलव्यापक वन्यभावकालीन जल उभयवद्धृत विषयिता प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्ट अन्य तत्र सामानाधिकरण्य विषयतायाः अभावात् तथैव प्रतिहेतु व्यापकता विशिष्ट साध्याभाव विषयक निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकता वत्वमपि अत्र अस्ति। जलव्यापको वन्यभावः जलमाश्च हृदः इति निश्चय विशिष्ट निश्चयत्वेन यथा प्रतिबन्धकता उच्यते तथा जलव्यापकता विशिष्ट वन्यभावत्वावच्छिन्न विषयता विशिष्ट जलवद्धृत विषयतात्वेन रूपेण कालीनत्व घटित विषयितायाः अपि प्रयोजकत्वम् अस्ति इति प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्टान्यत्व प्रतिहेतु व्यापकता विशिष्ट साध्याभाव निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्व रूप दलद्वयस्यैव अत्र सत्वात् तादृश उभयाभावः सुविषयतायां नास्ति इति नातिव्याप्तिः। स्वविषयितायाम् उभयाभावन्निवेश्य उभयभद्रते इति व्याप्तिः वार्यते इत्युक्तम्। परन्तु स्वविषयितायाम् उभयाभावनिवेशे अस्ति किञ्चित् बाधकम्। तथा हि घटः अभावविशिष्टव्यापक सामान्यत्वाभावकालीन सामान्यत्ववान् इत्यत्र पूर्वोक्तस्थले अभावविशिष्टव्यापक सामान्यत्वाभावकालीन सामान्यत्वाभावाभाववदवृत्तिमद्घटः सत्प्रतिपक्षः तत्र अधुना अव्याप्तिः प्रसरति। स्वविषयितापदेन उभयाभाववत् स्वविषयितापदेन इयं विषयिता धर्तुं न शक्यते यतो हि अस्यां विषयितायां निरुक्तोभयमेव अस्ति। तत्र उभयान्तर्गता प्रतिहेतुव्यापक साध्याभावसमानाधिकरण प्रतिहेतुविषयिता विशिष्टान्यत्वं तावत् निर्विवादम् अस्याः विषयितायाः व्यापकताघटितसत्प्रतिपक्षविषयिता अनात्मकत्वात्। द्वितीयांशस्तु वर्तते प्रतिहेतुव्यापक साध्याभावनिश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्वम् इति तदपि आयाति। यतो हि अभावविशिष्टव्यापक सामान्यत्वाभावकालीन सामान्यत्वाभावाभावपदवृत्तिमान् घटः इत्याकारक प्रकृत सत्प्रतिपक्षनिश्चये घटत्व अभावविशिष्टव्यापकत्वं भासते सामान्यत्वाभावे पुनः अभावविशिष्टवत्वं भासते धर्मिणी घटे इति कृत्वा अस्य निश्चयस्य अभावविशिष्टव्यापकः सामान्यत्वाभावः इति निश्चयविशिष्ट अभावविशिष्टवान् घटः इत्याकारकनिश्चयत्वेन प्रतिबन्धकत्वमस्ति इति कृत्वा अस्यां विषयितायाम् एतादृशसत्प्रतिपक्षविषयितायां तादृश प्रतिहेतुव्यापक साध्याभावनिश्चयवैशिष्ट्यघटितधर्मावच्छिन्ना प्रयोजकता वर्तते। इत्थञ्च अस्यां सत्प्रतिपक्षविषयितायां द्वितीयांशोऽपि आगतः प्रतिहेतुव्यापक साध्याभावनिश्चयवैशिष्ट्यघटितधर्मावच्छिन्न प्रयोजकतावत्वमिति। इत्थं तदुभयस्यैव सत्त्वे उभयाभाववत्वस्य विरहात् उभयाभाववतीया स्वविषयिता इत्युक्ते इयं सत्प्रतिपक्षविषयिता धर्तुं न शक्यते इति कृत्वा अस्मिन् सत्प्रतिपक्षविशेषे अव्याप्तिप्रसङ्गः। अतः उभयाभावः नैव निवेशनीयः। एवञ्च पूर्वोक्त उभयभद्रते अतिव्याप्तिः तदवस्थैव। अभावविशिष्टव्यापक सामान्यत्वाभावकालीन सामान्यत्वाभावाभाववदावृत्तिमद् घटे अव्याप्तिः आशंकिता। अयं सत्प्रतिपक्षः पूर्वपक्षव्याप्तिघटितः भवति। अत्र अव्याप्तेः वारणार्थम् एवं निवेश्यते। स्वविषयतायां पूर्वं
उभयाभावः निवेशितः इदानीं तृतीयाभावः निवेश्यते कथम् इति चेत् साध्याभावाभाववृत्ति विषयता विशिष्टान्यत्व प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्टान्यत्व प्रतिहेतु व्यापकता विशिष्ट साध्याभाव विषयक निश्चय वैशिष्ट्य घटित धर्माविच्छिन्न प्रयोजकतावत्व एतत् तृतीयाभावः निवेश्यते उक्तस्थले एतादृश उभयाभावस्य अभावेपि तृतीयाभावः आगच्छति प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्टान्यत्वं स्वविषयतायाम् अभाव विशिष्ट व्यापक सामान्यत्वाभावकालीन सामान्यत्वाभावाभाववद आवृत्तिवद् घट विषयितायाम् अस्ति तथैव प्रतिहेतु व्यापकता विशिष्ट साध्याभाव विषयक निश्चय वैशिष्ट्य घटित धर्माविच्छिन्न प्रयोजकतावत्वमपि अस्ति परन्तु साध्याभावाभाववद आवृत्ति विषयता विशिष्टान्यत्वं नास्ति वैशिष्ट्यञ्च पूर्वोक्तरीत्या निरूपितत्व तादात्म्य अन्यतर संबंधेन इयञ्च विषयता विशिष्टैव भवति इति कृत्वा तादृश साध्याभावाभाववद आवृत्ति विषयता विशिष्टान्यत्वाभाव प्रयुक्तः तृतीयाभावः स्वविषयतायाम् आगतः इति नाव्याप्तिः उक्त सत्प्रतिपक्षे भवतु सत्प्रतिपक्ष विशेषे अव्याप्तिवारणम् उभयवद्रदे च अतिव्याप्तेर्वारणं तावतापि अयं परिष्कारस्तु न निर्दुष्टः यतो हि अधुना स्वविषयितायां तृतीयाभावः निवेशितः प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयता विशिष्टान्यत्व प्रतिहेतु व्यापक साध्याभाव निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्व साध्याभावाभाववदवृत्ति विषयता विशिष्टान्यत्व एतत् तृतीयाभावः एवं रीत्या निवेश्यते चेत् तत्र प्रतिहेतु व्यापक साध्याभाव निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्वनिवेशः व्यर्थो भवति तस्य निवेशस्तु कृतः वर्तते साध्याभावाभाववदवृत्तिमत्पक्षात्मक सत्प्रतिपक्षस्य संग्रहार्थम् अन्यथा हि हरदोवन्यमान इत्यत्र वन्यभावव्याप्यवद्रदविषयितायां प्रतिहेतु व्यापक साध्याभाव समानाधिकरण प्रतिहेतु विषयिता विशिष्टान्यत्वस्यैव सत्वात् तदभावः नास्ति इति कृत्वा तस्याः सत्प्रतिपक्ष विषयितायाः संग्रहो न स्यादिति तत्र सत्प्रतिपक्षे अव्याप्ति स्यात् तस्य संग्रहार्थं प्रतिहेतु व्यापक साध्याभाव निश्चय वैशिष्ट्य घटित धर्मावच्छिन्नत्वं निवेशनीयम् एवं सति वन्यभाव व्याप्यवद्रद विषयितायां प्रतिहेतु व्यापक साध्याभाव निश्चय वैशिष्ट्य घटित धर्मावच्छिन्न प्रयोजकतावत्वं नास्ति इति तदभाव प्रयुक्त उभयाभावः आयाति इत्यतः सः अंशः निवेशितः आसीत् तादृश प्रयोजकतावत्वांशः परन्तु अधुना तृतीयांशः निवेशितो अस्ति साध्याभावाभाववदवृत्ति विषयता विशिष्टान्यत्वमिति तत्तु तादृश विशिष्टान्यत्वं नास्ति वन्यभावव्याप्यवद्रदविषयितायाम् इति तदभावप्रयुक्तस्यैव अभावस्य उभयाभावस्य सम्भवात् तत्र अभावप्रतियोगिकुक्षौ प्रतिहेतुव्यापक साध्याभावनिश्चय वैशिष्ट्य घटितधर्मावच्छिन्न प्रयोजकतावत्वनिवेशः व्यर्थ एव भवतो व्यर्थस्ते त्यज्यतामिति चेत् एवं सति किं भवति प्रतिहेतुव्यापक साध्याभाव समानाधिकरण प्रतिहेतुविषयता विशिष्टान्यत्व साध्याभावाभाववदवृत्ति विषयता विशिष्टान्यत्व एतदुभयाभावः निवेशनीयः स्वविषयितायामिति एवञ्च सति सत्यन्तदलं व्यर्थमेव भविष्यति मूलकारेण उपात्तं तावत् सत्यन्तदलं सत्प्रतिपक्षोन्नायके अतिव्याप्तिवारणाय परन्तु अधुना हृदोवन्यमानित्यत्र वन्यभावव्याप्यव्याप्यवद्रदे सत्प्रतिपक्षोन्नायके अतिव्याप्तिरिव न प्रसरति सत्यन्तदल अनुपादानेऽपि यतो हि अस्मिन् दले स्वविषयितापदेन वन्यभावव्याप्यव्याप्यवद्रदविषयिता धर्तुमेव न शक्यते तस्यां विषयितायां प्रतिहेतुव्यापक साध्याभावसमानाधिकरण प्रतिहेतुविषयिता विशिष्टान्यत्वमस्ति साध्याभावाभाववदवृत्तिविषयिता विशिष्टान्यत्वमस्ति तस्याः उन्नायकविषयितायाः व्यापकता घटित सत्प्रतिपक्षविषयिता अनात्मकत्वात्
साध्याभावाभाववदवृत्तिमत्पक्षविषयितात्मक सत्प्रतिपक्षविषयिता अनात्मकत्वात् इत्थञ्च उभयमेव अस्ति उभयाभावो नास्ति इति कृत्वा अनेन विशिष्टान्तराघटितत्वदलेनैव तस्य उन्नायकस्यापि वारणसम्भवे मूलकारोपात्त सत्यं तदलस्य वैयर्थ्यं प्रसज्यते। अतः पादघटितसत्प्रतिपक्षे प्रसक्त अव्याप्तेः वारणार्थं विशिष्टान्तरविषयितानिष्टप्रयोजकतायां प्रयोजकता विशिष्टान्यत्वन्निवेश्य अनुसृतपरिष्कारसरणिः दुष्टैवेति कृत्वा अवश्यं त्यक्तव्या। अपि तु बाधघटितसत्प्रतिपक्षे प्रसक्त अव्याप्तेर्वारणाय सम्पूर्णसत्प्रतिपक्षलक्षण आश्रितत्वमेव निवेशनीयं भवति विशिष्टान्तरे। इत्थञ्च उभयवद्रदे अतिव्याप्ति तादवस्थ्यं। तत्र विशिष्टान्तरपदेन तथाविधस्य कस्यचिदपि विशिष्टान्तरस्य अलाभात्। विशिष्टान्तरे तादृशत्वं निवेशनीयम् इति पूर्वमुक्तं। तादृशत्वं नाम सत्प्रतिपक्षलक्षणाश्रयत्वम्। एवं निवेश्यते चेत् वन्यभाव व्याप्यव्यापि उभयवद् अतिव्याप्तिः भवति इति शङ्का। तत्र समाधानम् उच्यते विशिष्टान्तरविषयितायां स्वावच्छिन्नविषयकत्व अव्यापकविषयताशून्यज्ञानीयत्वं निवेशनीयमेव। अन्यथा व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिः भवति। प्रतिहेतुव्यापकसाध्याभावसमानाधिकरणप्रतिहेतुमत्पक्षः लक्ष्यः। तत्र विशिष्टान्तरविषयितापदेन प्रतिहेतुव्यापकसाध्याभावकालेन प्रतिहेतुमत्पक्षः पक्षविषयिता यदि स्वीक्रियते तदानीं तावत् तादृशविषयता प्रयोज्यत्वेन अस्ति इति व्यापकताघटितसत्प्रतिपक्षमात्रे अव्याप्तिः प्रसजति। इमाम् अव्याप्तिं वारयितुं स्वावच्छिन्नविषयकत्व अव्यापकविषयताशून्यज्ञानीयत्वं विशिष्टान्तरविषयितायां निवेशनीयम्। एवञ्च विशिष्टान्तरविषयितापदेन कालीनत्व घटित पदार्थ निरूपित विषयिता स्वीकर्तुं न शक्यते इति तत्र वारणम्। प्रकृते विशिष्टान्तर पदार्थे तादृशत्वं न निवेशनीयम्। तर्हि तादृशत्वं यदि न निवेश्यते तर्हि वन्यभाव व्याप्य उभयवद्धे अतिव्याप्तिवारणं तु स्वरसत एव सम्भवति। तादृशत्वं निवेश्यते चेदेव वन्यभाव व्याप्य उभयवद्धे अतिव्याप्ति प्रसक्तिः। इदानीं तावत् स्वावच्छिन्नविषयकत्व अव्यापकविषयताशून्यज्ञानीया या विशिष्टान्तरविषयिता इति चेत् वन्यभावधदविषयिता स्वीक्रियते। तादृशविषयित्व अप्रयोज्यत्वं तावत् पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायां नास्ति इति अतिव्याप्तिवारणं सुकरं भवति। अतः तादृशत्वं न निवेशनीयम् इति अत्र सिद्धान्तिनः अभिप्रायः। तादृशत्वं न निवेश्यते चेत् अधुनाक्तरीत्या स्वावच्छिन्नविषयिता अव्यापकविषयिता शून्यज्ञानीयत्वमात्र निवेश्यते चेत् विशिष्टान्तरविषयितायां तर्हि व्यापकताघटितसत्प्रतिपक्षमात्रे अव्याप्तिप्रसङ्गः। ह्रदोवन्यमानित्यत्र स्वविषयितापदेन जलव्यापकवन्यभावसमानाधिकरणजलवद्रदविषयितायाः परिग्रहे तत्प्रयोज्यायां ह्रदतन्मिकवन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायां तादृशसत्प्रतिपक्षविषयिता अव्यापकविषयिता शून्यज्ञानीया या विशिष्टान्तरविषयिता नाम जलवद्रदविषयिता तस्याः जलवद्रदविषयितायाः प्रयोजकत्वमस्ति। अत्र च जलवद्रदविषयिता जलव्यापकवन्यभावसमानाधिकरणजलवद्रदत्वावच्छिन्न निरूपकताकविषयिता अव्यापकविषयिता शून्यज्ञानीयैव अस्ति। अतः सा अवश्यं विशिष्टान्तरविषयितापदेन धर्तुं शक्यते। तथाविधविशिष्टान्तरविषयिता प्रयोज्यत्वमेव अस्ति ह्रदतन्मिकवन्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायाम् इति व्यापकताघटितसत्प्रतिपक्षमात्रे अव्याप्तिः। अतः अवश्यं तादृशत्वमेव निवेशनीयं विशिष्टान्तरे। एवं सति अस्य एकदेशस्य जलवद्रदस्य ग्रहणासम्भवात् अव्याप्तेः वारणं सम्भवति।